श्री करुणारविन्दाभ्यां श्रीरामचन्द्रप्रभुणे नमः। चूडालङ्कृतविधौ बलाकृतवासुकिः भवभूतभव्याय लीलाताण्डवपण्डितः ग्राणजादिप्रभूतेन प्रत्यक्षं षड्विधं मतम् इति प्रत्यक्षविषये प्रत्यक्षं कथं भवति इति वक्तुम् आरभते। जन्यप्रत्यक्षं विभजते ग्राणजा इति। जन्यप्रत्यक्षं प्रत्यक्षम् इत्युक्ते जन्यप्रत्यक्षमेव अत्र विषयं भवति। पूर्वमपि उक्तम् आसीत् जन्यप्रत्यक्षस्य विषयः न ईश्वरप्रत्यक्षस्य विषयः इति गौतमसूत्रमपि तत्र दर्शितम् आसीत्। जन्यप्रत्यक्षं विभजते ग्राणजादेति। ग्राणजं रासनं चाक्षुषं स्पर्शनं श्रौत्रं मानसम् इति षड्विधं प्रत्यक्षम्। इन्द्रियाणि षडेन्द्रियाणि इति उक्तं खलु। पञ्चेन्द्रियाणि अन्तरेन्द्रियं मनः इति षडेन्द्रियाणि वर्तते। षडिन्द्रियेषु षड्विधं प्रत्यक्षं भवति। घ्राणजं प्रत्यक्षम् एकं, रासनं प्रत्यक्षम् एकं। घ्राणजं केवलं गन्धमेव, घ्राणज प्रत्यक्षं केवलं गन्धविषये एव भवति। रासनप्रत्यक्षं केवलं रसविषये एव भवति। किन्तु चाक्षुषप्रत्यक्षं सर्वविषयेषु भवति, अनेकविषयेषु भवितुम् अर्हति। चाक्षुषं चक्षुषा यत् प्रत्यक्षं, स्पर्शनं स्पर्शेन यत् प्रत्यक्षं, श्रौत्रम् इत्युक्ते श्रोत्र तदपि शब्दः एव भवति इति वक्तुं शक्यते। मानसप्रत्यक्षमपि अनेकविधः वर्तते। एवं षड्विधं प्रत्यक्षं भवति। न तु ईश्वरप्रत्यक्षस्य अविभजनात् न्यूनत्वं जन्यप्रत्यक्षस्यैव निरूपणीयत्वात् उक्तसूत्रानुसारत्वात्। ईश्वरप्रत्यक्षविषयस्य अविभजनम् अत्र न कृतं खलु, विभजनं न कृतं खलु। तत्र अविभजनमेव अस्ति खलु। ईश्वरप्रत्यक्षस्य विषये किञ्चिदपि उक्तं नास्ति खलु। न्यूनत्वं नास्ति वा इत्युक्ते जन्यप्रत्यक्षस्यैव निरूपणीयत्वात् उक्तसूत्रानुसारात्। प्रथममेव उक्तं ग्रन्थकारेण एवं नैयायिक गौतममहर्षिणा सूत्रे उक्तम् आसीत् जन्यप्रत्यक्षस्यैव निरूपणं भवति इति। तत्कारणात् जन्यप्रत्यक्षस्यैव इदानीं निरूपणीयत्वात् उक्तसूत्रानुसारात् तत्र न्यूनत्वं किमपि नास्ति, न भवेत् इति उक्तम् आसीत्। घ्राणस्य गोचरो गन्धः गन्धत्वादिरपि स्मृतः तथा रसो रसज्ञायाः तथा शब्दोऽपि च श्रुतेः। घ्राणेन्द्रियः गन्धं गृह्णाति। गोचरः इत्युक्ते किं भवति? गोचरः इत्युक्ते अस्माकम् इसमे प्रत्यक्षः इत्यपि वयं स्वीकुर्मः कि अत्र गन्धकारः भवति। गोचरः इत्युक्ते ग्राह्यः। घ्राणस्य गन्धः ग्राह्यः। घ्राणेन्द्रियेण गन्धं ग्राह्यते। गन्धरसः गन्धत्वादिः आदिपदेन अभावः अपि गृह्यते। यतः येन इन्द्रियेण या व्यक्तिः गृह्यते तेनैव इन्द्रियेण तद्गतः जातिः अभावः गृह्यते इति नियमः खलु। यदि घ्राणेन्द्रियेण गन्धः ग्राह्यः भवति चेत् घ्राणेन्द्रियेणैव गन्धत्वोऽपि गन्धजातिः अपि गन्धाभावः अपि अभावः अपि स्वीक्रियते। तथा रसो रसज्ञायाः तथा शब्दोऽपि च श्रुते। तथैव रसनेन्द्रियगोचरः कः भवति? रसः एव भवति। रसनेन्द्रियेण रसः एव इति न, रसत्वं रसाभावः अपि गृह्यते इति स्वीकरणीयं भवति। तदैव शब्दः इत्यपि उक्तं। शब्दः श्रोत्रेन्द्रियेण गोचरः किं भवति? श्रोत्रेन्द्रियेण गोचरः शब्दः भवति। शब्देन सह तत्र शब्दत्वं शब्दाभावः इति गृह्यते वा इत्युक्ते इदानीं वदति श्रोत्रेन्द्रियः। तदा किम् अग्रिमपङ्क्त्यां गोचरः इत्युक्ते ग्राह्यः इति ग्रन्थकारः स्वयमेव वदति। गन्धत्वादिरिति इति। यदा घ्राणेन्द्रियेण गन्धं स्वीक्रियते तेनैव खलु गन्धत्वमपि स्वीक्रियते। आदिपदेन गन्धत्वं गन्धाभावः अपि स्वीकर्तुं शक्यते। यतः येन इन्द्रियेण या व्यक्तिः गृह्यते तेनैव इन्द्रियेण खलु तद्गतजातिः तदभावश्च गृह्यते। अतः आदिपदेन एकमन्यदपि गृहीतुं शक्यते। आदिपदात् सुरभित्वादिपरिग्रहः, सुरभित्वम् अपि गृहीतुम्। आदि इत्युक्ते सुरभित्वम् असुरभित्वं च एतदपि गृहीतुं शक्यते।
एतदपि घ्राणेन्द्रियेण ग्रहीतुं शक्यते। गन्धस्य प्रत्यक्षत्वात् तद्वृत्तिजातिरपि प्रत्यक्षं। यदा घ्राणेन्द्रियेण गन्धस्य प्रत्यक्षं भवति, अतः गन्ध या व्यक्तिः गृह्यते खलु तद्वृत्तिः जातिरपि प्रत्यक्षा एव भवति इत्युक्तं। किन्तु गन्धाश्रयग्रहणे तु ग्रहणस्य असामर्थ्यम् इति बोध्यम् इति उक्तं। गन्धः अस्माभिः दृष्टं खलु षडिन्द्रियाणि इत्युक्ते तत्र चक्षुः त्वक् मनः एतत् त्रयमेव द्रव्यग्राहकाणि इति अस्माभिः पठितमेव अस्ति। चक्षुः त्वक् मनः। घ्राणं रसना श्रोत्रं तु चक्षुर्ग्राहकाणि नास्ति, गुणग्राहकाण्येव भवन्ति। अतः घ्राणस्य गन्धाश्रयं किं भवति? पृथ्वी भवति, द्रव्यं भवति खलु। द्रव्यग्रहणे तु घ्राणस्य असामर्थ्यमेव बोध्यं भवति। तथा रसः वर्तते। रसः इत्युक्ते रसनया ग्राह्यः रसः। अतः रसत्वादिसहितः। रसत्वादि इत्युक्ते तद्गता जातिः रसत्वं, तदभावः रसाभावः अपि स्वीकर्तुं शक्यते। तदा शब्दोऽपि शब्दत्वादिसहितः। शब्दः अपि यदा श्रोत्रेन्द्रियेण शब्दः गृह्यते, तद्गता जातिः शब्दत्वं, तदभावः आदिपदेन अभावः च गृहीतुं शक्यते एव, प्रत्यक्षं कर्तुं शक्यते एव। गन्धः रसः उद्भूतः बोध्यः, किन्तु सर्वमपि ग्रहीतुं शक्यते वा इत्युक्ते गन्धः घ्राणेन्द्रियेण, रसः रसनेन्द्रियेण यदा उद्भूतरूपे वर्तते तदेव उद्भूतरूपे एव तत्र ग्रहणं भवति। अनुद्भूतरूपत्वे सति तत्र गन्धस्यापि रसस्यापि ग्रहणं न भवति रसनया घ्राणेन। उद्भूतरूपं तत्र आवश्यकं भवति इति उच्यते। उद्भूतरूपं नयनस्य गोचरे द्रव्याणि तद्वन्ति पृथक्त्वसंख्या विभागसंयोगपरापरत्व स्नेहद्रवत्वं परिमाणयुक्तम्। उद्भूतरूपं नयनस्य गोचरे। यत्र उद्भूतरूपं वर्तते तदेव नयनस्य चक्षुः गोचरे इत्युक्ते प्रत्यक्षं भवति इत्युक्तं। तदैव तत्र द्रव्याणि तद्वन्ति इत्युक्ते उद्भूतरूपवन्ति द्रव्याणि किं भवति? उद्भूतरूपवन्ति द्रव्याणि प्रत्यक्षाणि पृथिवी अप् तेजः त्रयमेव भवति खलु। अन्यत् सर्वमपि उद्भूतरूपं चक्षुषा द्रष्टुं न शक्यते। अतः तद्वन्ति तदैव द्रव्याणि यदा उद्भूतरूपवन्ति पृथक्त्वं संख्या विभागः संयोगः परत्वम् अपरत्वं स्नेहः द्रवत्वं परिमाणयुक्तम् इत्युक्ते परिमाणेन सह एतदपि तत्र चक्षुषा गृहीतुं शक्यते। एते सर्वे पृथक्त्वादिजातयः, तदभावः, एतत् सर्वमपि कर्म तदेव क्रिया इत्युक्ते उत्क्षेपण अपक्षेपण आगोचरप्रसारणगमनानि वर्तते खलु। तेषां जातिः योग्यवृत्तिः इत्युक्ते यत्र प्रत्यक्षे योग्याः भवन्ति, प्रत्यक्षविषये अधिकरणवृत्तयः भवन्ति, तदा चक्षुषा प्रत्यक्षाः भवन्ति। तादृशः समवायः अपि प्रत्यक्षद्रव्यवृत्तिः भवति प्रत्यक्षः। समवायत्वं तदभावश्च तदेव स्वीकर्तुं शक्यते। एतान् सर्वान् चक्षुः कथं स्वीकरोति इत्युक्ते आलोकस्य गृह्णाति चक्षुः सम्बन्धात् केनचित् सम्बन्धेन ग्रहीतुं शक्यते। कः सम्बन्धः इत्युक्ते तत्र प्रकाशस्य आलोकस्य यदा प्रकाशं नास्ति चेत् अंधकारे तु चक्षुषा न ग्रहीतुं शक्यते। अतः आलोकः आवश्यकमेव भवति। आलोक उद्भूतरूपयोः साक्षात् सम्बन्धेन यत्र प्रकाशं वर्तते उद्भूतरूपमपि वर्तते, तत्र एतत् सर्वमपि चक्षुषा गृहीतुं शक्यते, प्रत्यक्षं कर्तुं शक्यते। किं प्रत्यक्षं कर्तुं शक्यते? द्रव्याणि पृथिव्यप्तेजः द्रव्याणि स्वीकर्तुं शक्यते। तेषां जातिः, तेषाम् अभावः, पृथक्त्वं संख्या विभाग संयोग परत्व अपरत्व स्नेह द्रवत्व परिमाण क्रिया जाति ये योग्यवृत्तिः प्रत्यक्षे योग्यविषयाः भवेयुः। अन्यदा अनुद्भूतरूपत्वे प्रत्यक्षयोग्याः न सन्ति चेत् चक्षुषा न ग्रहीतुं शक्यते। तादृशः समवायसम्बन्धः अपि तादृशः यदा भवति समवायत्वं तदभावः तदपि चक्षुषा ग्रहीतुं शक्यते इति उच्यते। उद्भूतरूपम् इति उद्भूतरूपस्य किं प्रयोजनम्? एतत् सर्वम् उद्भूतरूपविषये वदति। ग्रीष्म ऊष्मादौ अनुभूतं
ग्रीष्म ऊष्मादौ अनुद्भूतं रूपम् इति न तत् प्रत्यक्षम्। यदि ग्रीष्मकाले उष्मा भवति तस्य रूपः किमर्थं प्रत्यक्षम् अस्ति इति तत्र ग्रीष्म ऊष्मादौ अनुद्भूतं रूपं तत्र रूपम् अनुद्भूतं भवति इति अस्माभिः प्रथममेव चिन्तितम् आसीत् पठितम् आसीत्। यथा भर्जनस्थकपालवने किमर्थं न दृश्यते तदा ऊष्मादौ किमर्थं रूपं न दृश्यते इत्युक्ते तत्र अनुद्भूतरूपं वर्तते इति तत्र न प्रत्यक्षं भवति। तद्वन्ति इत्यस्य कः अर्थः इत्युच्यते उद्भूतरूपवन्ति इति। योग्येति योग्यमिति यत्र प्रत्यक्षयोग्यस्य विषयः तत्रैव प्रत्यक्षं भवति। यत्र उद्भूतरूपत्वं नास्ति तत्र प्रत्यक्षं न भवति। पृथक्त्वादिकमपि योग्यव्यक्तिवृत्तितया भवति। यदा पृथक्त्वं संयोगः विभागः संख्या सर्वमपि उक्तं खलु तत्र तदा पृथक्त्वादिकम् अपि परिमाणं सर्वमपि योग्यव्यक्तिवृत्तितया यत्र प्रत्यक्षयोग्ये व्यक्तित्वं वर्तते तादृशवृत्तितया एव चक्षुषा ग्रहणं भवति इति बोध्यं भवति। तादृशः इत्युक्ते योग्यव्यक्तिवृत्तिः। तत्र योग्यव्यक्तिवृत्तित्वम् अस्ति चेदेव चक्षुषा ग्रहणं भवति। चक्षुः योग्यत्वमेव कथं तदाह गृह्णाति। चक्षुः योग्यत्वम् इत्येव वक्तुं कथम् इत्युक्ते तस्य योग्यवृत्ति लौकिकप्रत्यक्षयोग्यपदार्थः तत्र समवायेन वृत्तिता योग्यप्रत्यक्षविषयः तत्र समवायेन वृत्तित्वं वर्तते इति। तादृशः इत्युक्ते किं भवति पदस्य योग्यव्यक्तिवृत्तिः इति। चक्षुप्रत्यक्षयोग्यपदार्थसमवेतः इत्यर्थः। चक्षुर्योग्यत्वं तदा भवति। कथं केन प्रयोगेन पृथक्त्वादिकं चक्षुर्जन्यप्रत्यक्षविषयं भवति इत्युक्ते आलोकसंयोग उद्भूतरूपं चाक्षुप्रत्यक्षे कारणं भवति। चक्षुरिन्द्रियजन्य लौकिक सर्वविधप्रत्यक्षः अपि एवमेव। तयोः केन सम्बन्धेन कुत्र कारणत्वम् इति तत्र वदति तदाह गृह्णाति इति। आलोकसंयोगः प्लस् उद्भूतरूपं यदा द्वयमपि वर्तते चेत् चाक्षुषप्रत्यक्षः तत्र चाक्षुषप्रत्यक्षे कारणं भवति। आलोकसंयोगः अपि कारणं भवति उद्भूतरूपमपि कारणं भवति। घटपटादिद्रव्यादिविषयकं चाक्षुषप्रत्यक्षं कार्यं भवति विषयतासम्बन्धेन घटादौ वर्तते। तत्र समवायसम्बन्धेन कारणे आलोकसंयोग उद्भूतरूप उद्भूतरूपमिति द्वयमेव वर्तते। अतः विषयतासम्बन्धेन द्रव्यविषयकप्रत्यक्षं प्रति समवायसम्बन्धेन आलोकसंयोग उद्भूतरूपयोः कारणत्वं तत्र वर्तते इति अस्माकं ग्रहणीयं वर्तते। द्रव्यसमवेतरूपादिप्रत्यक्षे स्वाश्रयसमवायसम्बन्धेन इत्युक्ते द्रव्यसमवेतरूपम् इत्युक्ते घटादिद्रव्यसमवायेन वर्तमानं यद् रूपं रश्मि यदपि वर्तते तत्र तस्य विषयतासम्बन्धेन प्रत्यक्षं प्रति प्रत्यक्षं विषयतासम्बन्धेन भवति खलु तादृशप्रत्यक्षं प्रति स्वाश्रयसमवायसम्बन्धेन आलोकसंयोग उद्भूतरूपयोः कारणत्वं वर्तते। स्वम् इत्युक्ते आलोकसंयोग उद्भूतरूपं च समवायेन तदाश्रयः घटः इति। तत्र समवायेन रूपादिकं वर्तते इति तादृशपरम्परासम्बन्धेन कारणम् आलोकसंयोगोद्भूतरूपे घटे वर्तते खलु। अतः द्रव्यसमवेतसमवेतस्य इत्युक्तम्। तदा द्रव्यसमवेतसमवेतस्य रूपत्वादेः प्रत्यक्षे स्वाश्रय समवेत समवाय सम्बन्धेन इत्युक्ते घटादिद्रव्यसमवेते रूपादौ समवेतं यद् रूपत्वादिकं जातिः तस्य प्रत्यक्षं कथं भवति इत्युक्ते स्वाश्रय समवेत समवायसम्बन्धेन आलोक उद्भूतरूपयोः कारणत्वं तत्र वर्तते। स्वं तत्र आलोकसंयोग उद्भूतरूपे तदाश्रयः घटः तत्र समवेतं रूपादि तत्र समवायेन रूपत्वादिकं वर्तते। तादृशपरम्परया कारणं तत्र आलोकसंयोग उद्भूतरूपत्वं च रूपत्वे वर्तते। तत्र विषयतासम्बन्धेन कार्यं प्रत्यक्षं भवति इति तत्र द्रव्यसमवेतसमवेतस्य रूपत्वादेः प्रत्यक्षं स्वाश्रय समवेत समवाय सम्बन्धेन भवति। उद्भूतरूपस्पर्शवद् द्रव्यं गोचरः सोऽपि च त्वचः रूपाण्यच्चक्षुषो योग्यं रूपम् अत्रापि कारणं द्रव्याध्यक्षे त्वचा योग्यः मनसा ज्ञानकारणम् इत्युक्तम्। अस्य समन्वयः एवं वक्तुं शक्यते अस्माभिः।
उद्भूत इति उद्भूतस्पर्शवद्द्रव्यं त्वचः गोचरः इत्युक्तम्। उद्भूतस्पर्शवत् यद्द्रव्यं वर्तते तत् त्वचः ग्राह्यं। सोऽपि उद्भूतरूपस्पर्शोऽपि सोऽपि इत्युक्ते उद्भूतरूपस्पर्शोऽपि स्पर्शत्वादिसहितः। यदा अस्माभिः गतजातिः अभावः गृह्यते तदैव स्पर्शः अपि यदा गन्धविषये उक्तं रूपविषये उक्तं तदैव स्पर्शः अपि उद्भूतस्पर्शः अपि स्पर्शत्वादिसहितः। स्पर्शत्वादिसहितः इत्युक्ते तत्र स्पर्शत्वं स्पर्शाभावः अपि ग्रहीतुं शक्यते, त्वचा ग्रहीतुं शक्यते इति। तदा एवं रूपान्यत् इत्युक्तं खलु। रूपान्यत् इत्युक्ते रूपभिन्नं। तत् कथं स्वीकर्तुं शक्यते? रूपभिन्नं रूपं विहाय इति तदर्थः। रूपभिन्नम् इत्युक्ते यत् द्रव्यगुणादिकं चक्षुषः योग्यं रूपभिन्नं तत्रापि रूपत्वभिन्नं रूपत्वादित् रूप अभावभिन्नं च स्वीकर्तुं शक्यते च यत् चक्षुषः योग्यं तत् त्वगिन्द्रियस्यापि ग्राह्यं। चक्षुषः यद् योग्यमेव भवति रूपभिन्नं ग्रहीतुं वा रूपत्वभिन्नं ग्रहीतुं वा रूप अभावभिन्नं वा ग्रहीतुं यदा चक्षुषः भवति तदैव त्वगिन्द्रियेणापि प्रत्यक्षं भवति इति उक्तं। तथा च पृथक्त्वसङ्ख्यादयः ये चक्षुग्राह्याः गुणाः उक्ताः एवं क्रियाजातयः योग्यवृत्तयः च ते त्वचः ग्राह्याः। प्रथमेव कारिकायाम् उक्तं खलु, क्रिया वर्तते तत्र योग्यवृत्तयै वर्तते ते अपि चक्षुषा ग्राह्याणि इति उक्तं खलु। तदैव यदा पृथक्त्वं संख्या विभागः सर्वमपि उक्तं खलु तत्र तादृशः चक्षुर्ग्राह्याः गुणाः उक्ताः ते तदैव क्रिया तदैव जातिः तदैव योग्यवृत्तयः ये सर्वेपि योग्यवृत्तयः स्यात्। आलोक उद्भूत संयोगेन तत्र योग्यवृत्तयः प्रत्यक्षयोग्यविषयः भवेत्। ते सर्वेपि यदा चक्षुषा ग्राह्याः भवन्ति ते सर्वेपि त्वचा अपि ग्राह्याः भवन्ति इति उक्तम्। अत्रापि इत्युक्ते त्वगीन्द्रियजन्येपि द्रव्यप्रत्यक्षे रूपं कारणं तथा च बहिरिन्द्रियजन्यद्रव्यप्रत्यक्षे रूपं कारणं भवति। नवीनास्तु बहिरिन्द्रियजन्यद्रव्यप्रत्यक्षे न रूपं वा न स्पर्शः वा कारणं प्रमाणाभावात् इति नवीनाः वदन्ति। किन्तु चाक्षुषप्रत्यक्षे रूपं स्पर्शनप्रत्यक्षे स्पर्शः कारणम् इति अन्वयव्यतिरेकात् अस्माभिः स्वीक्रियते। बहिरिन्द्रियजन्य द्रव्यप्रत्यक्षमात्रे किं कारणम् इति चेत् अतः वदन्ति बहिरिन्द्रियः त्वक् चक्षुः उभयं वर्तते खलु। तज्जन्ये द्रव्यस्य इत्युक्ते पृथ्वी तेजात्मकद्रव्यस्य प्रत्यक्षे समवायेन रूपं कारणं खलु इति उक्ते नव्याः वदन्ति। किं वदन्ति नवीनाः? न किञ्चित् बहिरिन्द्रियजन्यज्ञाने द्रव्यप्रत्यक्षमात्रे केवलं रूपं वा स्पर्शं वा न कारणं तत्र प्रमाणं किञ्चिदपि नास्ति इति वदन्ति। तत्र रूपसत्त्वे वायुप्रत्यक्षसत्त्वं रूपाभावे वायुप्रत्यक्षाभावः इति अन्वयव्यतिरेकः एव वर्तते तत्र। अतः न किञ्चिदपि तत्र कारणत्वेन स्वीक्रियते इति नव्याः वदन्ति। तदा आत्मावृत्तिशब्दभिन्नविशेषगुणवत्वं वा प्रयोजकम् अस्ति। ये द्रव्यवृत्तिलौकिकविषयतासम्बन्धेन प्रत्यक्षं प्रति बहिरिन्द्रियस्य कारणत्वं वदामः। आत्मनि कार्यसत्त्वेपि कारणं वा कारणाभावात् व्यतिरेकविचारः भवेत्। अतः सम्बन्धांसे द्रव्ये किं करणीयम्? आत्मान्यत्वम् इति वक्तव्यं भवति। प्रत्यक्षत्वम् इत्युक्ते निश्चित प्रत्यक्षः अपि भवितुमर्हति। अतः तत्र कालिकसम्बन्धः वा समवायसम्बन्धः वा उपसम्बद्धत्वा वक्तव्यं भवति। यदि बहिरिन्द्रियं मनोभिन्नम् इति अपि वक्तव्यं भवति। अतः एवमादीनि कल्पना तु तत्र अस्माकं गौरवमेव भवति। अतः एतद् रूपादि तादृशगुणत्वमेव। अतः रूपादिविशेषगुणः एव बहिरिन्द्रियजन्यप्रत्यक्षद्रव्यज्ञानं प्रति प्रयोजकं भवतु इति
वादः अङ्गीक्रियते। तत्र आत्मनः बहिरिन्द्रियजन्यप्रत्यक्षवारणाय आत्मावृत्ति इत्यपि तत्र वक्तुं शक्यते अस्माभिः। आकाशादिजन्यप्रत्यक्षवारणाय शब्दभिन्नेति तदपि वक्तव्यं भवति। कालादेहजन्यप्रत्यक्षवारणाय विशेषः इत्यपि वक्तुं शक्यते। अतः बहिरिन्द्रियजन्यप्रत्यक्षविषयं प्रति उद्भूतरूपस्यैव कारणं लाघवमिति स्वीक्रियते। शरीरकृतं लाघवम् एतत् सर्वमपि आत्मावृत्तिशब्दभिन्नविशेषं। आत्मावृत्ति शब्दभिन्नं विशेषगुणवत्तम् एतत् सर्वमपि लक्षणे अस्माकं वक्तव्यं भवति। अन्यथा तद् गुरुभूतं भवेत्। अतः अत्र प्रयोजकं किं वर्तते? बहिरिन्द्रियस्य प्रत्यक्षविषयं प्रति उद्भूतरूपस्यैव कारणं तदेव लाघवम् इति स्वीक्रियते। रूपस्य कारणत्वे लाघवमिति चेत् न वायोः त्वगिन्द्रियेण अग्रहणप्रसङ्गात्। तदा नवीनाः किं वदन्ति? लाघवम् इति वदन्ति, तदा न स्वीक्रियते। यतः वायोरूपाभावेन त्वगिन्द्रियेण अग्राह्यं भवति। तस्मात् रूपं कथं कारणं भवति? यदि रूपं कारणम् इति वदन्ति चेत् वायोरूपाभावेन त्वगिन्द्रियेण अग्राहकत्वं खलु स्यात्। रूपमेव तत्र उद्भूतरूपस्यैव लाघवं प्रत्यक्षं प्रति इति उक्तं चेत् बहिरिन्द्रियजन्यप्रत्यक्षविषयं प्रति यदि त्वचा स्पर्शः अनुभूयते तत्र कथम् अनुभूयते? तत्र तु वायोरूपाभावेन त्वगिन्द्रियेण अग्रहणमेव स्यात् खलु। तस्मात् रूपं न कारणम् इति तत्र वदन्ति। तदा नवीनः वदन्ति इष्टापत्तिः अस्माकमपि तदेव रूपं न कारणम् इत्येव खलु वयमपि वदामः इति तेषां मतः। प्राचीनाः किं वदन्ति? प्रभायाः अप्रत्यक्षत्वापत्तिः स्यात् उद्भूतस्पर्शाभावात्। यदा उद्भूतस्पर्शं तत्र नास्ति तदा प्रभायाः तत्रापि किं भवति? उद्भूतस्पर्शाभावात्। यत्तु तदपि नवीनैः उक्तम् अस्माकम् इष्टापत्तिरेव, रूपं कारणं नास्ति इति खलु वयं वदामः इति तेषां। तस्मात् प्रभां पश्यामि इष्टापत्तिरे चेत् उद्भूतरूपस्पर्श एव लाघवात् कारणम् अस्तु। सर्वमपि एवमेव वदामः चेत् अस्माकं स्वीकृतं न्यायं किं वदति? उद्भूतस्पर्श एव लाघवात् कारणमस्तु इति तेषां वादः। तदेव अत्र उक्तं प्रभाया अप्रत्यक्षत्वे तु इष्टापत्तिरेव इति किं नेष्यते? तस्मात् प्रभां पश्यामि इतिवत् प्रभां पश्यामि इति अनुभवस्य उभयमतेपि सिद्ध्यति एव। प्रभां पश्यामि इति उभयनवीनाः प्राचीनाः तयोः मते तु सिद्धतया उभयमतेपि सिद्धतया तदप्रत्यक्षे इष्टापत्तिः नाङ्गीक्रियते। इष्टापत्तिः तत्र न एष्यते। तस्मात् प्रभां पश्यामि इतिवत् वायुं स्पृशामि इति प्रत्ययस्य सम्भवात् वायोरपि प्रत्यक्षं सम्भवत्येव। यदि प्रभां पश्यामि इत्यत्र वयम् उभयमतेपि सिद्धं भवति इति कारणात् अङ्गीकुर्मः। तत्र इष्टापत्तिः नाङ्गीक्रियते रूपं कारणमिति यदा वदामः तदा वायुं स्पृशामि इत्यत्रापि स्पर्शस्य हेतुत्वं यदा रूपस्य चाक्षुषप्रत्यक्षं प्रति उक्तं तदेव स्पर्शस्य हेतुत्वं वाचप्रत्यक्षं प्रति पृथक् स्वीकरणीयं भवति, सम्भवत्येव। अतः वायुं स्पृशामि इति प्रत्ययस्यापि सम्भवात् वायोः अपि प्रत्यक्षं सम्भवत्येव खलु। बाहिरेन्द्रियजन्य द्रव्यप्रत्यक्षमात्रे न रूपस्य न वा स्पर्शस्य हेतुत्वम् इत्युक्तं। तदा वायुप्रभयोः एकत्वं गृह्यते एव। क्वचित् द्वित्वादिकमपि काचित् संख्यापरिमाणादि अग्रहः दोषात् इत्युक्ते। तदा वायुप्रभयोः विलक्षणसंयोग अभावस्थले किं भवति? द्वित्वं परिमाणं च गृह्यते। तदा तत्र द्वितीयोऽयं महान् वायुः इति वदामः चेत् तत्र द्वित्व परिमाणस्य प्रत्यक्षं भवितुं नार्हति। अतः तादृशविलक्षणसंयोगः द्वित्वादीन् न उत्पादयति। द्वित्वादि न उत्पद्यते चेत् तत्र दोषः भवति इति ते वदन्ति इत्युक्तम्। अतः एतत् अस्माकं सम्यक् अवगमनार्थम् इतः परमपि ग्रन्थं पठितव्यम् अस्ति। धन्यवादाः, नमस्काराः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्।